धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् यूढां द्रुपदपुत्रेण तव शिष्येण धीमता पश्चैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मों यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टिकेतुष्टिकेतिनः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैबश्च नरपुङ्गवः पुरुयुधामन्युश्च विक्रान्ता सूतमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयश्च सर्व एव महारथः अस्माकं तु विशिष्टाये तानि बोधा द्विजोत्तमा भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीष्माभिरक्षितम् अयनेषु च सर्वेषु यथा भागवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जयनाहर्षं कुरुरुद्धपितामहः सिंहनादं विनोद्योचै शङ्खौ दद्मौ प्रपवन् ततः श्वेतर्हेः युक्ते पणवानकगोमुखाः सैहस्य वैवभ्यान्यन्तं सशब्दसुमुलोऽभवत् ततः श्वेतर्हेः युक्ते मातीस्यन्दने स्थितौ माधवः पाण्डवाश्चैव दिव्यौ शङ्खौ प्रदद्मतो पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रौ दद्मौ महाशङ्खं भीमकर्मारुकोदरः हरि ओम् ॐ हरि ओम्।